ऐं ह्रीं श्रीं श्रीचक्रराजनिलयायै नमः। ॐ ऐं ह्रीं श्रीं त्रैलोक्यमोहनचक्रस्वामिन्यै नमः। ॐ ऐं ह्रीं श्रीं सर्वसापरिपूरकचक्रस्वामिन्यै नमः। ॐ ऐं ह्रीं श्रीं सर्वसंक्षोभणचक्रस्वामिन्यै नमः। ॐ ऐं ह्रीं श्रीं सर्वसौभाग्यदायकचक्रस्वामिन्यै नमः। ॐ ऐं ह्रीं श्रीं सर्वार्धसाधकचक्रस्वामिन्यै नमः। ॐ ऐं ह्रीं श्रीं सर्वरक्षाकरचक्रस्वामिन्यै नमः। ॐ ऐं ह्रीं श्रीं सर्वरोगहरचक्रस्वामिन्यै नमः। ॐ ऐं ह्रीं श्रीं सर्वसिद्धिप्रदचक्रस्वामिन्यै नमः। ॐ ऐं ह्रीं श्रीं सर्वानन्दमयचक्रस्वामिन्यै नमः।